अथैकपञ्चाशः सर्गः। तेषाम् तु तुमुलम् शब्दम् वानराणाम् महौजसाम् नर्दताम् राक्षसैः सार्धम् तदा शुश्राव रावणः। स्निग्धगम्भीरनिर्घोषम् श्रुत्वा तम् निनदम् भृशम् सचिवानाम् ततस्तेषाम् मध्ये वचनमब्रवीत्। यथासौ सम्प्रहृष्टानाम् वानराणामुपस्थितः बहूनाम् सुमहान्नादो मेघानामिव गर्जताम्। सुव्यक्तम् महती प्रीतिरेतेषाम् नात्र संशयः। तथा हि विपुलैर्नादैश्चक्षुभे लवणार्णवः। तौ तु बद्धौ शरैस्तीक्ष्णैर्भ्रातरौ रामलक्ष्मणौ। अयम् च सुमहान्नादः शङ्काम् जनयतीव मे। एवम् च वचनम् चोक्त्वा मन्त्रिणो राक्षसेश्वरः उवाच नैरृतांस्तत्र समीपपरिवर्तिनः। ज्ञायताम् तूर्णमेतेषाम् सर्वेषाम् च वनौकसाम्। शोककाले समुत्पन्ने हर्षकारणमुत्थितम्। तथोक्तास्ते सुसम्भ्रान्ताः प्राकारमधिरुह्य च। ददृशुः पालिताम् सेनाम् सुग्रीवेण महात्मना। तौ च मुक्तौ सुघोरेण शरबन्धेन राघवौ। समुत्थितौ महाभागौ विषेदुः सर्वराक्षसाः। सन्त्रस्तहृदयाः सर्वे प्राकारादवरुह्यते। विवर्णा राक्षसा घोरा राक्षसेन्द्रमुपस्थिताः। तदप्रियम् दीनमुखा रावणस्य च राक्षसाः। कृत्स्नम् निवेदयामासुर्यथावद्वाक्यकोविदाः। यौताविन्द्रजिता युद्धे भ्रातरौ रामलक्ष्मणौ। निबद्धौ शरबन्धेन निष्प्रकम्पभुजौ कृतौ। विमुक्तौ शरबन्धेन दृश्येते तौ रणाजिरे। पाशानिव गजौ छित्त्वा गजेन्द्रसमविक्रमौ। तच्छ्रुत्वा वचनम् तेषाम् राक्षसेन्द्रो महाबलः। चिन्ताशोकसमाक्रान्तो विवर्णवदनोऽभवत्। घोरैर्दत्तवरैर्बद्धौ शरैराशीविषोपमैः। अमोघैः सूर्यसङ्काशैः प्रमथ्येन्द्रजितायुधी। तदस्त्रबन्धमासाद्य यदि मुक्तौ रिपू मम। संशयस्थमिदम् सर्वमनुपश्याम्यहम् बलम्। निष्फलाः खलु संवृत्ताः शराः पावकतेजसः। आदत्तम् यैस्तु सङ्ग्रामे रिपूणाम् जीवितम् मम। एवमुक्त्वा तु सङ्क्रुद्धो निःश्वसन्नुरगो यथा। अब्रवीद्रक्षसाम् मध्ये धूम्राक्षन्नाम राक्षसम्। बलेन महता युक्तो रक्षसाम् भीमविक्रमा। त्वम् वधायाशु निर्याहि रामस्य सह वानरैः। एवमुक्तस्तु धूम्राक्षो राक्षसेन्द्रेण धीमता। परिक्रम्य ततः शीघ्रम् निर्जगाम नृपालयात्। अभिनिष्क्रम्य तद्वारम् बलाध्यक्षमुवाचः। त्वरयस्व बलम् शीघ्रम् किञ्चिरेण युयुत्सतः। धूम्राक्षवचनम् श्रुत्वा बलाध्यक्षो बलानुगः। बलमुद्योजयामास रावणस्याज्ञया भृशम्। ते बद्धघण्टा बलिनो घोररूपा निशाचराः। विनद्यमानाः संहृष्टा धूम्राक्षम् पर्यवारयन्। विविधायुधहस्ताश्च शूलमुद्गरपाणयः। गदाभिः पट्टिशैर्दण्डैरायसैर्मुसलैरपि। परिघैर्भिन्दिपालैश्च भल्लैः पाशैः परश्वथैः। निर्ययो राक्षसा घोरा नर्दन्तो जलदा यथा। रथैः कवचिनस्त्वन्ये ध्वजैश्च समलङ्कृतैः। सुवर्णजालविहितैः खरैश्च विविधाननैः। हयैः परमशीघ्रैश्च गजैश्चैव मदोत्कटैः। निर्ययुर्नैरृतव्याघ्रा व्याघ्रा इव दुरासदाः। वृकसिंहमुखैर्युक्तम् खरैः कनकभूषितैः। आरुरोहरथम् दिव्यम् धूम्राक्षः खरनिस्वनः। स निर्यातो महावीर्यो धूम्राक्षो राक्षसैर्वृतः। हसन् वै पश्चिमद्वारात् धनूमान्यत्र तिष्ठति। रथप्रवरमास्थाय खरयुक्तम् खरस्वनम्।
प्रयान्तम् तु महाघोरम् राक्षसम् भीमदर्शनम् अन्तरिक्षगताः क्रूराः शकुनाः प्रत्यषेधयन् रथशीर्षे महाभीमो गृध्रश्च निपपातः ध्वजाग्रे ग्रथिताश्चैव निपेतुः कुणपाशनाः रुधिराद्रो महान् श्वेतः कबन्धः पतितो भुवि विस्वरम् चोत्सृजन्नादान् धूम्राक्षस्य निपातितः बवर्ष रुधिरम् देवः सञ्चचाल च मेदिनी प्रतिलोमम् बवौ वायुर्निर्घातसमनिस्वनः तिमिरौघावृतास्तत्र दिशश्च न चकाशिरे स तूत्पातांस्ततो दृष्ट्वा राक्षसानाम् भयावहान् प्रादुर्भूतान् सुघोरांश्च धूम्राक्षो व्यथितोऽभवत् मुमुहो राक्षसाः सर्वे धूम्राक्षस्य पुरःसराः ततः सुभीमो बहुभिर्निशाचरैर्वृतोऽभिनिष्क्रम्य रणोत्सुको बली ददर्शताम् राघव बाहुपालिताम् महौघकल्पाम् बहुवानरीम् चमूम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 51 सर्गः।